नमो नमः। संस्कृतनीडे सर्वेषां स्वागतम्। अस्माकं पाठ्यविषयः भवति वैयाकरणसिद्धान्तकौमुद्याः संज्ञाप्रकरणं। तत्र मङ्गलश्लोकं वयं पठामः। तत्र हि मङ्गलश्लोकः विद्यते। मुनित्रयं नमस्कृत्य तदुक्तिपरिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अत्र प्रश्नः भवति केन विरच्यते? भट्टोजिदीक्षितेन विरच्यते। कारणं हि यस्य ग्रन्थस्य रचयिता भवति भट्टोजिदीक्षितः। एवं च श्लोकस्य अन्वयः भवति मया भट्टोजिदीक्षितेन मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते इति। अत्र श्लोके यानि पदानि विद्यन्ते तानि वर्णयामः। तत्र आदौ आगच्छति मुनित्रयम् इति पदम्। मुनीनां त्रयं मुनित्रयम् इति षष्ठीतत्पुरुषसमासः भवति। तेन मुनित्रयशब्दः निष्पद्यते। तस्मात् मुनित्रयशब्दात् द्वितीयाविभक्तौ एकवचने मुनित्रयम् इति रूपं भवति। अत्र प्रश्नः भवति कः मुनि इति। यः मन्यते स एव मुनिः भवति। मन्यते नाम किं? जानाति। वैदिकतत्त्वानि यः जानाति स मुनिः भवति, अर्थात् वैदिकतत्त्वानां ज्ञाता। तत्र अस्ति त्रयशब्दः। मुनित्रयम् इत्यत्र त्रयशब्दः। त्रयशब्दः कथं निष्पन्नः? तथा हि त्रयः अवयवाः यस्य समुदायस्य इति विग्रहे त्रिशब्दात् तयप्रत्यये त्रयम् इति रूपम्। त्रयः अवयवाः यस्य समुदायस्य स समुदायः त्रयं भवति। अत्र त्रिशब्दात् तयप्रत्ययः भवति। त्रिशब्दात् हि साक्षात् न तयप्रत्ययः भवति। अत्र हि वस्तुतः विभक्त्यन्तादेव त्रिशब्दात् तयप्रत्ययः भवति। अतएव उच्यते त्रिशब्दात् जस् प्रत्ययान्तात् संख्याया अवयवे तयप् इति सूत्रेण तयप्रत्ययः भवति। कस्मिन् अर्थे? समुदाये अर्थे। ततः तयप्रत्ययस्य तयस्य द्वित्रिभ्यां तयस्य अयच् वा इति वार्तिकेन अयच् आदेशः भवति। ततः प्रक्रियाकार्ये त्रयशब्दः निष्पद्यते। तत्र त्रयशब्दस्य अर्थः भवति त्रयः अवयवा यस्य समुदायस्य स समुदायः। तदेव उच्यते त्रयशब्दस्य त्रि अवयव विशिष्ट समुदाय इत्यर्थः। यस्य समुदायस्य त्रयः अवयवाः सन्ति स समुदाय एव त्रयशब्देन उच्यते। एवञ्च मुनीनां त्रयं मुनित्रयम्। अत्र मुनित्रयशब्दस्य कः अर्थः? त्रयाणां मुनीनां समुदायः इत्यर्थः भवति। ततः परम् आगच्छति नमस्कृत्य इति पदम्। नमस्कृत्य इति पदं कथं निष्पन्नं? तत्र हि उच्यते आदौ क्रीधातोः त्वाप्रत्यये कृत्वा इति त्वाप्रत्ययान्तं पदं निष्पद्यते। कृत्वा इति त्वाप्रत्ययान्तेन सह यदा नमस् इत्यस्य योगः भवति तदा उर्यादि चुडाचश्च इति सूत्रेण नमस् इत्यस्य गतिसंज्ञा भवति। अत्र कृत्वा इत्यत्र क्रीधातुः अस्ति। क्रीधातोः अर्थः भवति क्रिया। एवञ्च क्रियायोगे नमस् इति शब्दस्य उर्यादिगणे पठितस्य गतिसंज्ञा भवति। ततः कुगतिप्रादयः इति सूत्रेण गतिसमासः भवति नमस् इत्यस्य कृत्वा इत्यस्य च। ततः परं नमस्पूर्वकत्वात् त्वाप्रत्ययस्य स्थाने लियप्रत्यये प्रक्रियाकार्ये नमस्कृत्य इति रूपं भवति। नमस्कृत्य नाम किं? प्रणम्य। तत्र मुनित्रयं नमस्कृत्य इत्यत्र नमस्कारक्रिया या अस्ति तत्र कर्म भवति मुनित्रयम्। तत्र सूत्रं हि कारकप्रकरणे अस्ति कर्मणि द्वितीया। कर्मणि द्वितीया इति सूत्रेण कर्मार्थे द्वितीया विभक्ति भवति। एवञ्च मुनित्रयशब्दात् द्वितीया विभक्तौ मुनित्रयम् इति रूपम्। एवं मुनित्रयं नमस्कृत्य इत्यस्य कः अर्थः भवति? त्रयाणां मुनीनां समुदायं समाहारं प्रणम्य। अर्थात सूत्रकारं पाणिनिम्
वार्तिककारं कात्यायनं भाष्यकारं पतञ्जलिं च प्रणम्य। एवं मुनित्रयं नमस्कृत्य इति पदद्वयं व्याख्यातं। ततः परम् आगच्छति तदुक्तिः परिभाव्य इति पदद्वयम्। तत्र तेषाम् उक्तयः तदुक्तयः इति षष्ठीतत्पुरुषसमासः भवति। अत्र निष्पन्नयः तदुक्तः तस्य द्वितीया बहुवचने तदुक्तिः इति रूपम्। अत्र प्रश्नः भवति यत् तदुक्तिः इति पदम् आदौ उक्तं, ततः परम् आगच्छति परिभाव्य इति पदं कथं निष्पन्नम् इति प्रश्नः भवति। तत्र परिपूर्वकात् चुरादौ पठितात् भूधातोः लियप्रत्यये परिभाव्य इति रूपम्। चुरादौ यः धातुः तिष्ठति तस्मात् किं भवति, स्वार्थिकः णिच् प्रत्ययः भवति। एवं परिपूर्वकात् चुरादौ विद्यमानात् भूधातोः लियप्रत्यये परिभाव्य इति रूपम्। अत्र इदानीं प्रश्नः, तत्पदेन कस्य ग्रहणं स्यात्? तत्पदं हि बुद्धिस्थं गृह्णाति, अर्थात् बुद्धौ यं चिन्तयामि तं गृह्णाति। अत्र परिभाव्य इत्यस्य पुनः अर्थद्वयम् अस्ति। किं किं? तत्र एकः अर्थः भवति विचार्य, द्वितीयः अर्थः भवति परित्यज्य तिरस्कृत्य इति वा। एवञ्च तत्पदेन यदा मुनित्रयस्य ग्रहणं भवति तदा परिभाव्य इत्यस्य विचार्य इत्यर्थः, अर्थात् तदुक्तिः परिभाव्य इत्यस्य अर्थः मुनित्रयस्य वचनानि विचार्य। एवं तत्पदेन यदा प्राचीनाः वैयाकरणाः गृह्यन्ते, प्राचीना वैयाकरणा नाम प्रक्रियाकौमुदीकारादयः, तदा परिभाव्य इत्यस्य तिरस्कृत्य इत्यर्थः भवति। अर्थात् तदुक्तिः परिभाव्य इत्यस्य तदा अर्थः भवति प्राचीनानां वैयाकरणानां वचनानि तिरस्कृत्य इति। अत्र एकः प्रश्नः भवति, तत्र परिभावस्तिरस्क्रिया इति कोशे प्राप्यते। परिभावः नाम किं? तिरस्कारः। एवमेव तत्र एकं सूत्रं प्राप्यते, परो भुवः अवज्ञाने इति। तेन सूत्रेण परिपूर्वकात् भूधातोः अवज्ञाने अर्थे विद्यमानात् घञ् प्रत्ययः भवति। इदानीम् अवज्ञानं नाम किं? तिरस्कारः। एवञ्च कोशात् सूत्राच्च ज्ञातं परिपूर्वकभूधातोः तिरस्कार अर्थः अस्ति। तर्हि कथं विचारार्थः सम्भवति? खलु उक्तं परिभाव्य नाम विचार्य। अत्र उत्तरं भवति यत् परिपूर्वकभूधातु तिरस्कारार्थे भवति इति तु सत्यं, परन्तु तिरस्कारार्थे एव भवति इति नास्ति। कारणं, यदि तिरस्कारार्थे एव भवति तर्हि परो भुवो अवज्ञाने इति सूत्रे अवज्ञाने इति विशेषणं नापेक्षते। अवज्ञाने इति विशेषणात् दानादेव अस्य अन्यः अर्थः अपि विद्यते इति ज्ञायते। अर्थात् तिरस्कारार्थे यः परिपूर्वकभूधातुः अस्ति तस्मादेव घञ् प्रत्ययः भवति, अन्यस्मिन् अर्थे यः अस्ति तत्र घञ् प्रत्ययः न भवति। एवञ्च अस्य धातोः अन्यः अर्थः अपि अस्ति इति ज्ञायते। तेन अस्य धातोः विचारार्थत्वमपि सम्भवति। तत्र विचारार्थे यथा प्रयोगः नैषधीयचरिते मनसा परिभाव्य किञ्चित् इति। परिभाव्य नाम किं? मनसा विचार्य किञ्चित् इति अर्थः अत्र आगच्छति। एवञ्च विचारार्थः अपि सङ्गच्छति। अत्र इदानीं कश्चन प्रश्नः मनसि अवश्यम् उदेति। अत्र एकवारमेव शब्दद्वयम् उच्चारितं, नाम तदुक्तिपरिभाव्य इति शब्दद्वयं, तर्हि मुनित्रयोक्तिः विचार्य प्राचीनानां वचनानि परित्यज्य इति अर्थद्वयं कथं सम्भवति? सत्यमेव, एकवारम् उच्चारितं तर्हि अर्थद्वयं कथं सङ्गच्छते? तत्र उत्तरं भवति, अत्र एकशेषेण उच्चारणं भवति। अर्थात् अत्र वक्ता एकवारमेव उच्चारयति, किन्तु बोधकाले तु
तदुक्तिः परिभाव्य इति द्विरावृत्ति कार्या अर्थात वारद्वयं वक्तव्यं। तेन तत्र प्रथमे यः तदुक्तिपरिभाव्य इत्यंशः अस्ति तेन मुनित्रयस्य वचनानि विचार्य इत्यर्थः आगच्छति। द्वितीयः यः अंशः अस्ति तदुक्तिपरिभाव्य इति तेन प्राचीनानां वैयाकरणानां प्रक्रियाकौमुदीकारादीनां वचनानि परित्यज्य इति अर्थद्वयं सुलभम्। एवं तदुक्तिपरिभाव्य इत्यंशः दृष्टः। ततः परम् आगच्छति इयम् इति पदम्। इदं शब्दस्य स्त्रीलिङ्गे प्रथमाविभक्तौ एकवचने इयम् इति रूपम्। अत्र इयम् इति वैयाकरणसिद्धान्तकौमुद्याः विशेषणं भवति। इदानीं प्रश्नः भवति, अत्र इदमस्तु सन्निकृष्टे इति कारिका अस्ति, तत्र उच्यते समीपे विद्यमानस्य एव इदम् इति शब्देन निर्देशः भवति, परन्तु यदा अयं मङ्गलश्लोकः उक्तः मुनित्रयमिति मङ्गलश्लोकः तदा सिद्धान्तकौमुदी ग्रन्थः नास्ति। एवञ्च तदा सिद्धान्तकौमुदीग्रन्थस्य अविद्यमानत्वात् कथं सन्निकृष्टः ग्रन्थः कथमिति इयमिति उच्यते। अत्र उत्तरं भवति सिद्धान्तकौमुदी यद्यपि नास्ति परन्तु सिद्धान्तकौमुदी भट्टोजीदीक्षितस्य बुद्धौ अस्ति, सा हि बुद्धिस्था, अतः सा सन्निकृष्टा भवति। तस्मादेव अत्र इदं शब्देन निर्देशः सिद्ध्यति। ततः परम् आगच्छति वैयाकरणसिद्धान्तकौमुदी इति पदम्। वैयाकरणसिद्धान्तकौमुदी इत्यत्र आदौ वैयाकरणशब्दः अस्ति। वैयाकरणशब्दः कथं निष्पन्नः इति प्रश्नः मनसि आगच्छति। अत्रोच्यते व्याकरणम् अधीयते विदन्ति वा एते वैयाकरणाः, अर्थात व्याकरणं ये अधीयते पठन्ति विदन्ति नाम जानन्ति ते एव वैयाकरणाः भवन्ति। अत्र तदधीते तद्वेद इति सूत्रमस्ति एकम्। तदधीते तद्वेद इति सूत्रेण किं भवति, व्याकरणशब्दादेव अण्प्रत्ययः भवति। अण्प्रत्यये च प्रक्रियाकार्ये वैयाकरणशब्दः निष्पद्यते। तत्र प्रक्रियाकार्यं महदस्ति अतः एव नोच्यते, तेन वैयाकरणशब्दः निष्पन्नः। इदानीम् अत्र प्रश्नः भवति, अस्माकं यद् व्याकरणशास्त्रमस्ति तत्र व्याकरणशब्दः कथं निष्पन्नः, तथा उच्यते व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति विग्रहे बीपूर्वकाद् आङ्पूर्वकात् क्री धातोः करणादिकरणयोश्च इति सूत्रेण ल्यूट् प्रत्यये व्याकरणशब्दः निष्पन्नः। व्याक्रियन्ते नाम किं, व्युत्पाद्यन्ते, अर्थात् येन शास्त्रेण शब्दानां व्युत्पत्तिः भवति, प्रकृतिप्रत्ययादि कल्पनं भवति, तत् शास्त्रं व्याकरणम्। एवञ्च व्याकरणशब्दः कथं निष्पन्नः, वैयाकरणशब्दश्च कथं निष्पन्नः ज्ञातः। एवं तत्र वैयाकरणानां सिद्धान्ताः वैयाकरणसिद्धान्ताः इति षष्ठी तत्पुरुषसमासः। सिद्धान्तः नाम कः, सिद्धान्तः नाम प्रमाणैः यः अर्थः निर्णीतः भवति स सिद्धान्तः। अतः एव उच्यते सिद्धान्तो नाम प्रमाणैर्निर्णीतार्थः। एवं सिद्धान्त नाम कः ज्ञातः। ततः परं कौमुदी इति पदम् आगच्छति। कौमुदीशब्दस्य कः अर्थः इति प्रश्नः मनसि आयाति। अतः उच्यते कौमुदी नाम का। अत्र उत्तरं भवति कौ मोदते या सा कौमुदी। कौ नाम पृथिव्यां, मोदते रमते, या सा कौमुदी भवति। सामान्यतया कौमुदी नाम ज्योत्स्ना भवति, चन्द्रकिरणम्। इदानीमत्र प्रश्नः भवति, अस्तु कौमुदी नाम चन्द्रकिरणं, वैयाकरणसिद्धान्तकौमुदी इत्युच्यते। वैयाकरणसिद्धान्तानां कौमुदी इति सङ्गच्छते वा? वैयाकरणसिद्धान्तैः सह कौमुद्या कः सम्पर्कः? एवञ्च अत्र कौमुदीपदम् असङ्गतमिति भाति। कारणं किं, कौमुदीपदं ज्योत्स्नावाचकं। तदा
कौमुदीपदस्य वाच्यार्थः अत्र न संगच्छते ज्योत्स्नारूप अर्थः। अतएव कौमुदीपदस्य कौमुदीशब्दस्य कौमुदीसदृशे लक्षणा भवति। अतएव टीकासु उच्यते वैयाकरणानां सिद्धान्ताः वैयाकरणसिद्धान्ताः तेषां कौमुदीव कौमुदी वैयाकरणसिद्धान्तकौमुदी। कौमुदी यथा सर्वं वस्तु रात्रौ प्रकाशयति तथैव वैयाकरणसिद्धान्तान् प्रकाशयति। अतएव उच्यते वैयाकरणानां ये सिद्धान्ताः तेषां प्रकाशिका। इदानीम् अत्र प्रश्नः अस्तु कौमुदीपदस्य कौमुदीसदृशे लक्षणा तत्र सादृश्यं कीदृशं? सादृश्यं हि अत्र त्रिविधं भवति। प्रकाशकत्वं, तापशमकत्वम्, आह्लादकत्वं च। प्रकाशकत्वं नाम यः प्रकाशयति स प्रकाशकः भवति। तापशमकः ताप नाम संतापः दुःखं तस्य शमकः नाशकः। आह्लादकः नाम चित्तसन्तोषजनकः। यः चित्तसन्तोषं जनयति सः आह्लादकः भवति। अत्र सादृश्यं पश्यामः। तत्र प्रथमं सादृश्यं प्रकाशकत्वं। यथा कौमुदी रात्रौ सर्वं वस्तु प्रकाशयति तथैव सिद्धान्तकौमुदी अपि वैयाकरणसिद्धान्तान् प्रकाशयति। अवगतं? ततः परम् आगच्छति तापशमकत्वम् अर्थात् संतापनाशकत्वं। यथा कौमुदी सूर्यतापं शमयति तथैव सिद्धान्तकौमुदी महाभाष्यादि ग्रंथाध्ययनरूपं संतापं शमयति। रात्रौ सूर्यः न विद्यते तदा सूर्यतापः न भवति। सूर्यतापस्य शमनं करोति ज्योत्स्ना। तथैव सिद्धान्तकौमुदी महाभाष्यादि ग्रंथानां अध्ययनेन यः संतापः भवति तस्य शमनं करोति। ततः परम् आगच्छति तृतीयं सादृश्यम् आह्लादकत्वं। यथा कौमुदी रात्रौ चित्तम् आह्लादयति तथैव सिद्धान्तकौमुदी वैयाकरणसिद्धान्तज्ञापनेन वैयाकरणानां चित्तम् आह्लादयति। कौमुदी ज्योत्स्ना किं करोति? रात्रौ चित्तम् आह्लादयति। तथैव सिद्धान्तकौमुदी नामक ग्रन्थः अनायासेन वैयाकरणसिद्धान्तान् प्रतिपादयति। तेन वैयाकरणानां चित्ते आह्लादः सन्तोषः भवति। एवं सादृश्यं दृष्टम् अर्थात् कौमुद्या सह वैयाकरणसिद्धान्तकौमुद्याः यानि सादृश्यानि तानि दृष्टानि। ततः परम् आगच्छति विरच्यते इति पदम्। विपूर्वकस्य रज् धातोः अक्षरविन्यास इत्यर्थः भवति। अक्षरविन्यास नाम किं? लेखनम्। तथा हि विपूर्वकाद् रज् धातोः कर्मणि नाम कर्मवाच्ये वर्तमानकाले यः लट् प्रत्ययः भवति तत्र तप्रत्यय कदा भवति? प्रथमपुरुषस्य एकवचने विरच्यते इति रूपं। विरच्यते नाम किं? निर्मीयते। एवञ्च अत्र श्लोकस्य अर्थः भवति मया भट्टोजि दीक्षितेन मुनित्रयं सूत्रकारं पाणिनिं वार्तिककारं कात्यायनं भाष्यकारं पतञ्जलिञ्च नमस्कृत्य प्रणम्य तदुक्तिः मुनित्रयस्य वचनानि परिभाव्य विचार्य तदुक्तिः प्राचीनानां वैयाकरणानां वचनानि तिरस्कृत्य च इयं बुद्धिस्था वैयाकरणसिद्धान्तकौमुदी तन्नामकः नाम वैयाकरणसिद्धान्तकौमुदी नामकः ग्रन्थः विरच्यते निर्मीयते। एवं श्लोकस्य अर्थः प्रतिपादितः। सर्वेभ्यो नमो नमः। तत्र अग्रिमे पाठे मङ्गलश्लोकस्य द्वितीयव्याख्यानं कुर्मः।